नो भद्राकृतभोजन्तु विश्वतो दधातु अपरीता तद्विदा देवानो यथा तदमुद्रदे असन्नप्रायुगो रक्षिकारो दिवे दिवे देवानां भद्रासुमतिर्यजो यतां देवानां मुरातिरभिनो निवर्ततां वा देवानां कुंसत्यमुपते दिमावयन् देवानायो प्रतिरन्तु जीवते तान् पूर्वयानि विदाहो महे भयं मित्रमदितिं दक्षमत्रिधम् अर्जवरं वरुणगुं सोमवस्विना सरस्वतेन शुभगामयत्कर्ता तन्नो पातो मयो बुभातु वेगजन् तन्माता पृथिवी तत्पिता द्योः तद्ग्रावाणः सोमसुतो मयो भुवत्तदस्विना कृणुतं दिव्याजुभम् तमीतारं जगदत्सुगत्पतिं धियं जिन्नवमवसेयुः महे भयं मा भूभानो जता भेदता मसद्रधे रक्षिता पायुरदः स्वस्तये स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु बृहस्पतिर्मरुतः पृथ्वीमातरः सुवरञ्जावान् विदते भुजगमयः अग्निजिह्वामनवः सूर्यचक्षुषो विश्वेनो देवा अभृतागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येत् माक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्ट्वा गुंसस्तनोभिर्वसेमहि देवहितं जडायो सतमेन्नु सरदो अन्ति देवा भवन्ति मानो मध्यारेरिकतायुगन्तो आदित्यद्योरदितिरन्तरिक्षमदितिर् माता सपिता सपुत्राः विश्वे देवा आदिते पञ्चजना आदित्यजातमदित्यजात्वं द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिरुम शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेरि यतो यतः समेहते ततो न अभयं कुरु शन्नः कुरु प्रजाभ्यो वयन्नः पत्न्यः विश्वानि देव सवितर्दुरितानि पराशुभा जगदन्तन्नः शुभा ॐ श्रीमन्महागणाधिपतये नमः। वामहस्ते अक्षतानि गृहीत्वा बाएं हाथ में चावल